यज्ञे पुरुत्सुमर्त्यमपापाजेषु यञ्जुनाः सयन्ता शश्वतीरिषाः न कीरस्य सहन्द्यवर्येत कयस्यचित् वाजो अस्ति श्रवायाः सवाजं विश्वदर्शनिरर्मद्भिरस्तु तरोत विप्रेभिरस्तु सनीता जराबोधतद्भिविड्ढि विषे विषे यज्ञियाय स्तोमं रुद्राय दृशीकं स नो महानिमानो धूमकेतुः पुरुश्चन्द्रः धिये वाजाय हिन्वतो सरेवां इव विश्वतीर्थैभ्यः केतुश्रोणोतु नः उत्थैरग्निर्बृहद्भानुः नमो महद्भ्यो नमो अर्भकेभ्यो नमो युवभ्यो नमः आशिनेभ्यः यजामदेवाञ्जदि शक्नवाम माज्याय शस्यं समावृक्षिदेवाः सहनाववतु तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः ओम नोरीरिषोमापराधाः येन सपत्ना अपदे भवन्विन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरिस्पृशं मोग्रञ्चेत्तारमधिराजमक्रन् आचम्या ओम केशवाय स्वाहा अर्चत प्रार्चत प्रियमेधासो अर्चता अर्चनोदु पुत्रका उत पुरन्न धृष्ट्वर्चता अर्चत प्रार्चता ओम विश्वेत्ताते चवनेषु प्रवाच्याय च गर्भमघवन्निन्द्रजुन्वते पारावतै यत्पुरुषं भृतं वस्वपावृणो शरभाज ऋषिबन्धवे आचम्या ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अधोक्षराय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे ओम शुभाभ्यां शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे वरदवर्षे वरदखण्डे शताब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णा गोदावर्योर्मध्यदेशे समस्तदेवता भगवद्भागवत आचार्यसन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमाणेन प्रभवाषष्टिसंवत्सराणां मध्ये श्रीमत्पराभवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे कृष्णपक्षे द्वादश्यां वासरः द्यवासरे इन्दुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायामस्यां शुभेदौ यमानस्य गोत्रोद्भवस्य जडनोळ्ळगोत्रोद्भवस्य यनुमल रेवंतरेड्डी नामधेयस्य धर्मपत्नी गीतारेड्डी नाम्न्याः कौण्डिन्यगोत्रोद्भवः सत्यनारायण रेड्डी नामधेयस्य नैमिषा नाम्न्याः रियांशु नामधेयस्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं तेलंगाणा राष्ट्र मुख्यमंत्री महाभागस्य यजमानत्वेन प्रधानार्चकेन पंडितवरेण आचार्यत्वेन समस्त ऋत्विग्वरेण्यसह अस्मिन् राष्ट्रे अनावृष्टि दुरितक्षय दुर्भिक्षदारिद्र्य दोष निवारणार्थं कृष्णवेणी नदी सहित समस्त नदी नद तडाग कूप कूसा कासार कुल्यादि जलाशयानां
ఆనుమూలాగ్రే పరిపూర్ణ జల సమృద్ధ్యర్థం కాలే వర్షో పర్జన్య పృథివీ సస్యశారిణీ ఇది ఆశీర్వచన సిద్ధ్యర్థం పర్జన్య దేవత అనుగ్రహ సకల సువృష్టి ధారాపాద వర్ష ప్రాప్త్యర్థం తద్వారా కర్షక కార్మిక పశుపక్ష్యాది సమస్త జీవకోటి ప్రాణరక్షణార్థం రాష్ట్రస్య సస్యశ్యామల సుభిక్ష